पुरुषानहम् अश्वपूर्वां रथमध्यामस्तिनादप्रबोधिनी श्रियं देवी मुखह्वये श्रीर्मा देवी सुषता आंसोः चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये। लक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोदबिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मिरास्वेऽस्मिन् कीर्तिवृद्धिं ददातु मे। क्षुत्पिपासामलां ज्येष्ठामलक्ष्मीर्नाशयाम्यहो अभूतिमसमृद्धिं च सर्वां निर्मलमे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां हरीशनीं ईश्वरीगुं सर्वभूतानां तामिहोपक्वये श्रियं। श्रीर्मे भजतु लक्ष्मीर्मे नश्यतु मनसः काममापूतिं वाचः सत्यमशीमहि पशूनां रूपमन्यस्य मयश्रियतां सः श्रियं वासय मे कुले मातरं पद्ममालिनी आपस्वदन्तु सिद्धानि शक्तिहितावसमे गृहे देवीं मातरं श्रियं वासय मे कुले आस्यां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावह आर्द्रां यः करणिं यष्टिं सुवर्णां हेममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां महावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽश्वान् विन्देयं पुरुषानहं महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो महालक्ष्मी प्रचोदयात्। ॐ जातवेदसे सुनवाम सोममरावीयतो इदः दिवेदः स नः परुषतति दुर्गाणि विश्वानादेव शरणयाय संयोः विश्वानिनो दुर्गः जातवेदस्सिन्धुन्ननाव गिरिताधिपर्षि अग्ने अद्रिवन् भुवेम परमान् पुरस्तातु स नः परुषतति दुर्गाणि विश्वाक्षामर्देवो अविदुरितातिग्निः प्रत्नोशक्तिर्यो अध्वरेषु सनाश्च होतानभ्यच्च षष्ठी स्वाञ्चाग्नि प्रणवं विप्रयस्वास्मभ्यं च सौभगमाय यजस्व गोभिर्जुष्टं मयजो निषिक्तं तवेन्द्रं विष्णु प्रणुसञ्चरेण नाकस्य पृष्ठमपि संवसानो वैष्णवीं लोकयमादयन्तां आद्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गिः प्रचोदयात्। ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिब्रह्मणोऽधिपतिब्रह्मा शिवो मे अस्तु सदाशिवो। आयने ते परायणे दुर्वारोहन्तु पुष्टिः राश्च पुण्डरीकाणि समुद्रस्य गृहायने यायादधे आयन्दो वृष्टिरक्रमे दशनन्मातः पुनः पितरं च प्रियं स्वः भृगुं शर्धामविराजति वाक्पतङ्गाय शिश्रिये गत्यस्य वहद्युभिः अस्य प्राणादपानस्य प्रतिरोचनादित्यन्महिषस्वः परोपमन्युना स्वयं राज सत्यं गोपरिमेदिनि सोपरिवत्तङ्गाय माधवीं माधवप्रियां लक्ष्मीं प्रियसखीं देवीं नमाम्यच्युतवल्लभां तनुर्धराय विद्महे सर्वसिद्ध्यै च धीमहि तन्नो धराः प्रचोदयात्। पुष्यति विश्वमानशतु साध्यामदासमायुर्मया सहस्रमेण सहसा सहस्रदा अस्मान् स्वोजप्रतनासुरैः अभागः सन्नपरेः तोमस्तिकवस्त्रस्ताः सविषस्य प्रचेतः मन्द्रामन्यो अत्र पृथिवीनां स्वातनूर्बल येयायमेः अयन्ते अस्मतमे हर्वा पञ्चमे वाच्च मे मनुश्च मे चक्षुश्च मे श्रोत्रं च भूतानि च मे स्थानि च मे परोभूष च मे शरीराणि च मे देश्चञ्चमाधिपत्यं च मे मन्यश्च मे धामश्च मेमश्च मे मुखश्च मे जैमा च मे महिमा च मे बलिमा च मे प्रतिमा च मे वर्ष्मा च मे द्वाभुजा च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगश्च मे धनं च मे वसश्च मे तिथिश्च मे क्रीडा च मे मोदश्च मे जातं च मरुद्धं च मरुद्धिश्च मे लुप्तं च मे गुप्तिश्च मे मतिश्च मे सुमतिश्च मे सञ्च मे मयस्ते सञ्च मे मयश्च मे प्रयञ्च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे मस्त्यश्च मे यशश्च मे भगश्च मे प्रतिमश्च मे यन्ता च मे भर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे सन्तिश्च मे ज्ञात्रं च मे सूश्च मे प्रसूश्च मे वीरं च मे लयश्च मे कृतं च मे व्रतं च मे यक्ष्मं च मे नामयश्च मे जीवायुश्च मे दीर्घायुक्तं च मे नमित्रं च मे भयं च मे सदं च मे शरीरं च मे शूषा च मे सुधीनं च मे पुष्टं च मे पुष्टिश्च मे भूज मे बहु च मे बहु च मे भूयश्च मे पूर्णं च मे पूर्णफलं च मे सुधिश्च मे पूजवाश्च मे तञ्च लङ्घनश्च मे नमश्च मे श्यामानाश्च मे इन्दाराश्च मे अश्मा च मे मृत्तिका च मे गिर्यश्च मे गिरिश्च महाश्च मे वीरुरश्च मे ओषधयश्च मे पुष्टपत्यं च मे पुष्टपत्यं च मे धान्याश्च मे पशवकारण्याश्च यज्ञेन कल्पन्तां हर नमः पार्वतीपतये हर हर महादेव। ईश्वर भगवान् की, ईश्वर भगवान् की, ईश्वर भगवान् की, ईश्वर भगवान् की। सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलं हृदये वेदकं सर्वं यद्धोतं यश्च भव्यं पितामृतत्वशेषां पुरुषः पादोऽस्येहा भवान् पुनः ततो विश्वविक्रमः अधि तस्मात् स जातो अत्यतिष्ठत तस्यार्थोऽभिमतो बुधः यत्पुरुषेण हरिताः देवायुक्तामतङ्गतावसन्तो अस्यासीराज्ञो भीष्मयज्ञस्य कर्तरिः सप्तास्यासन्नयः त्रिसप्तसमिधकृताः देवायज्ञं गानः अवत्रं पुरुषं वसन्तं यज्ञं बर्हिषि प्रोक्षन्नो पुरुषं जातमग्रतः तेन देव अयजन्ता साध्या ऋषयश्च ये तस्माज्ञान सर्वः कुतः यतः सामानि दिग्भिरे छन्दागुं जगद्भिरे तस्मादु यजुस्तस्मादजायत तस्मादश्वामजायन्तागेतेतो अजाततः गावो हदिग्भिरे तस्मात्तु तस्माज्जाता अजामयः यत्पुरुषं व्यदधुः अतिथाव्यकल्पयन् हर नमः पार्वतीपतये हर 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 महादेव महादेव शम्भो शङ्कर। ॐ गन्धाभिषेकप्रियणे ॐ अतिथाव्यकल्पयन् मुखं किमस्य तौ बाहु आवोरोपादां चक्षो सूर्यो अजायन्ता मुखादिन्द्रश्चाग्निश्च प्राणात् वायुरजायत नाभ्या आसीत् अन्तरिक्षं शीर्ष्णौ द्यौ समवर्तत मध्यां भूमिर्दृशस्तोत्रातु तथा लोकादु अकल्पयन्नु वेदाहमेतं पुरुषं महन्तो आदित्यवर्णौ तमसस्तु पादे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा अभिवदन् यदहस्ते धाता पुरुश्च यमुदा जहारा शक्रः प्रविद्वान् प्रविशत्य अस्रः त्वमेवं विद्वानमृत एव भवति नान्यः पन्थ विद्यते यनाय प्रजापतिश्च हृदिगर्भे अन्तः अजायमानो बहुधा विजायते तस्य वीरा परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्यो आटपतीयो देवानां पुरोहितः पूर्वो देवेभ्यो पादः नमो रुद्राय ब्राह्मणे ऋतं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन्नु यस्यैवं ब्राह्मणो विद्यात् तस्य देवा संवसेरीष्पते लक्ष्मीश्च पत्न्योः अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ यात्वं इष्टं मनीषाणाम् अमं मनीषाणां सर्वं मनीषाणां।